ओम श्री परमात्मने नमः श्रीमद् भगवत गीता अथ पञ्चदशोऽध्यायः श्री भगवान उवाच ऊर्ध्वं मूलमधःशाखं अश्वत्थं प्राहुरव्ययं जिन्दांसि यः सपर्णानि यस्तु वेदस्स वेदवित् अधश्चोध्वं प्रसूतास्तस्य शाखा गुण प्रबुद्ध विषय प्रबाला अधश्च मूला यनु संततानि कर्मानुबंधीनि मनुष्यलोके न रूपमत्सेह ततोपलभ्यते नान्तो न चादिर्न स संप्रतिष्ठा अश्वत्थमेलं सुविरूढमूलम् अशंगशस्त्रेण चित्वा तत्पदं तत्परिमानितव्यै यस्मिन् गतान् निवतन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यत प्रबुद्धिं प्रसृता पुराणि निर्माणमोहाजितसङ्गदोषः अद्यामनिद्या विनिबुद्धकामा द्वन्द्वैर्विमुक्ता सुखदुःखसव्यैर्गच्छन्तमूढा पदमाव्ययन्तत् तद्भासयते सूर्य न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममेवांशो जीवलोके जीवभूतः सनातनः मनःशस्त्राणि इन्द्रियाणि प्रभृतिष्ठानि कर्षति शरीरं यदवाप्नोति यच्चाकृत्क्रमतीश्वरः गृहि द्वैत्वानि संसह्याति वायुर्गन्धानि वाशयात् श्रोत्रां चक्षुस्पच्चनं च रसनं ग्राणमेव च अदिष्टश्चाय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थितौ वापि भुञ्जानं वा गुणवितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चेनं पश्यन्त्यात्मन्निवस्थितं यतन्तो प्रकृतात्मानो नयनं पश्यन्त्य चेतसः यदादिजगतं तेजो जगद्भासयते किलं यच्चान्द्रमसि यच्चानु तत्तेजो विद्धि मामकं कामाविश्च च भूतानि धारया न जमोजसा पुष्णमि चौषधिक् सर्वा सोमो भूतत्व रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देवमाश्रितः प्राणापानसमायुक्तः पचन्मन्नै चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्कृतिज्ञा पुनरो मनैं च एतैः सर्वै अमवेदवेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमो पुरुषो लोके चरश्चाक्षर एव च चरश्चस्मानि भूतानि कूटस्थो चर उच्यते उत्तमः पुरुषोऽस्त्वं यः परमात्मेच्युदान्तरः यो लोकत्रयमाविश्य बिभर्तव्ययकीश्वरः यस्मात् शरमतीतोऽहम् अक्षमादपि चोत्तमः अतोऽस्मि लोके वेदेन च प्रतीतः पुरुषोत्तमः यो मामेवमुसम्मूढो जानाति पुरुषोत्तमम् स सर्वविद्वदति मां सर्वभावेन भारत इति गुह्यति मम शास्त्रम् इति मुक्तं मया नगा एतद्बुद्ध्वा बुद्धिमान् स्यात्
कुन्दकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः जय श्रीकृष्ण।